वक्रतुंड महाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरवे सर्वलोकानां विषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। नारायणं पद्मभुवं वसिष्ठं शक्तिं च तत्पुत्रपराशरं च व्यासं शुकं गौडपदं महान्तं गोविन्दयोगीन्द्रमथास्य शिष्यं श्रीशङ्कराचार्यमथास्य पद्मपादं च अस्तामलकं च शिष्यं तं तोटकं वार्तिककारमन्यान् अस्मद्गुरून् सन्ततमानतोऽस्मि। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अपार करुणा सिन्धुं ज्ञानधं शान्तरूपिणं श्रीचन्द्रशेखर गुरुं प्रणमामि मुदान्वहम्। यत्कृपालेशमात्रेण पुमान् पूर्णः प्रजायते तं वन्दे ब्रह्मविद्धुर्यं सद्गुरुं चन्द्रशेखरम्। साक्षात् कृतं दयानन्दं परमार्थस्वरूपिणं तत्त्वज्ञानप्रशास्तारं प्रणतोऽस्मि परं पदम्। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। सूत्रार्थो वर्ण्यते यत्र सूत्रार्थो वर्ण्यते वाक्यैः सूत्रानुकारिभिः सूत्रानुकारिभिः स्वपदानि च वर्ण्यन्ते स्वपदानि च वर्ण्यन्ते भाष्यं भाष्यविदो विदुः। भाष्यं भाष्यविदो विदुः। ॐ आप्यायन्तु ममाङ्गानि आप्यायन्तु वाक्प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि चक्षुश्रोत्रमफलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदम्
सर्वं सर्वं ब्रह्मोपनिषदम् ब्रह्मोपनिषदम् माहं ब्रह्म निराकुर्याम् माहं माहं ब्रह्म ब्रह्म निराकुर्याम् निराकुर्याम् मा ब्रह्म निराकरोत् मा ब्रह्म ब्रह्म निराकरोत् निराकरोत् अनिराकरणमस्त्वनिराकरणं मे अस्तु अनिराकरणमस्त्वनिराकरणं मे निराकरणमे अस्तु अस्तु तदात्मनि निरतेय उपनिषत्सु धर्मास्ते मयि सन्तु तदात्मनि तदात्मनि निरतेय निरतेय उपनिषत्सु उपनिषत्सु धर्मास्ते धर्मास्ते मयि मयि सन्तु सन्तु ते मयि सन्तु ते ते मयि मयि सन्तु सन्तु। ॐ शान्तिः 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 ॐ शान्ति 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 शान्तिः शान्तिः। येनेषितं पतति प्रेषितं मनः येनेषितं पतति प्रेषितं मनः येन प्राणः प्रथमः प्रैतियुक्तः येन प्राणः प्राणः प्रथमप्रीतियुक्तः येनेषितां वाचमिमां वदन्ति येनेषितां वाचमिमां वदन्ति चक्षुश्रोत्रं कवुदेवो युनक्ति चक्षुश्रोत्रदेवो युनक्ति युनक्ति श्रोत्रस्य श्रोत्रं मनसो मनो यत् श्रोत्रस्य श्रोत्रं मनसो मनो यत् वाचो वाचं सौ प्राणस्य प्राणः वाचो हवाचं सौ प्राणस्य प्राणः चक्षुषश्चक्षुरतिमुच्य धीराः चक्षुषश्चक्षुरतिमुच्य धीराः प्रेत्यास्मालोकादमृता भवन्ति प्रेत्यास्माल्लोकादमृता भवन्ति यस्मात् श्रोत्रादेहे अपि यस्मात् श्रोत्रादेहे अपि श्रोत्राद्यात्मभूतं ब्रह्म श्रोत्रादि आत्मभूतं ब्रह्म अतः अतः न तत्र चक्षुर्गच्छति न तत्र चक्षुर्गच्छति न वाग्गच्छति न वाक्गच्छति नो मनो न विद्मः नो मनो न विद्मः न विजानीमो यथैतदनुशिष्यात् न विजानीमो तदनुशिष्यात् अन्यदेव तद्विदितादतो अविदितादधि अन्यदेव तद्विदितादतो अविदितादधि इति शुश्रुमदीराणाम् इति शुश्रुमपूर्वेषां येनस्तद्व्याचचक्षिरे इति पूर्वेषां येनस्तद्वाचचक्षिरे प्रथममन्त्रः प्रश्नरूपेण वर्तते। द्वितीयमन्त्रतः आचार्यस्य प्रतिवचनम्। केनेषितं पतति
इति प्रश्नः क्रियते शिष्येन। इत्युक्ते मनः प्रवृत्तीनां कः प्रेरकः, कः प्रेरयिता इति प्रश्नः शिष्यस्य। तस्य प्रतिवचनं श्रोत्रस्य श्रोत्रम्। तदेव अत्र भाष्यकारे संग्रहरूपेण उक्तम् अस्ति संबन्धवाक्ये। श्रोत्रादिः अपि श्रोत्रादि आत्मभूतं किं तत् ब्रह्म इति। श्रोत्रस्य श्रोत्रमिति इत्यादिना यद्यपि प्रतिवचनं दत्तम् आचार्येण, तथापि तत्र स्पष्टतया तत्त्वस्वरूपस्य उपदेशः न वर्तते इति चिन्तनात् अत्र आचार्यः सुस्पष्टं विस्पष्टम् आचार्य विस्पष्टं क्रियते। न तत्र मनः तत्र तत्र इति युक्ते परमात्मनि ब्रह्मणि परमपुरुषे प्रेरके अथवा मनप्रवृत्तीनां प्रेरकः यः तत् तस्मिन् परमपुरुषे चक्षुः चक्षुः चक्षुरिन्द्रियं न गच्छति। चक्षुरिन्द्रियं चक्षुषा रूपज्ञानम् अथवा वर्णज्ञानं भवति। तदेव चक्षुषः चक्षु इन्द्रियस्य प्रयोजनम्। अतः चक्षुः स्वव्यापारं न करोति, न गच्छति इति। इत्युक्ते चक्षुरिन्द्रियं तु प्रत्यक्ष इन्द्रियं, प्रत्यक्ष एव। श्रोत्रं चक्षु त्वक् घ्राणं स्पर्श इति प्रत्यक्ष एव वर्तते चक्षुः। तेन चक्षुः इति पदेन प्रत्यक्षप्रमाणस्य प्रत्यक्षप्रमाणस्य उपलक्षणरूपेण वर्तते चक्षुः इति। प्रत्यक्षप्रमाणेन लब्धुं न शक्यते, ज्ञातुं न शक्यते इत्यतः तत्र चक्षुः न गच्छति इति वाक्यस्य। प्रत्यक्षादिप्रमाणेन ज्ञातुं न शक्यते इत्यर्थः। चक्षुः इति उपलक्षणमेव। तेन चक्षुः श्रोत्रं त्वक् घ्राणं स्पर्श त्वगिन्द्रिय इत्यादिभिः ज्ञातुं न शक्यते। प्रत्यक्षप्रमाणं तत्र न उपतिष्ठते इत्यर्थः। किमर्थम्? अतीन्द्रियत्वात्। न तु इन्द्रियविषयः, परमात्मा न तु इन्द्रियविषयः। ईश्वरः सर्वेश्वरः तु इन्द्रियविषयः, अतीन्द्रियः। अतः एव अगोचरं गोविन्दं परमानन्दं गोचरम् अगोचरम् इति विवेकचूडामणि मंगलश्लोके उक्तम् अस्ति। गोविन्दं परमानन्दं तत्र अगोचरम् अगोचरम् इति वेदान्तसारे अखण्डं सच्चिदानन्दम् अवाङ् मनसगोचरम् अगोचरम् इति। अगोचरम् इन्द्रिय अगोचरम् अतीन्द्रियः इत्यर्थः। इन्द्रियातीतः प्रत्यक्षप्रमाण अगोचरः। न वाग् गच्छति, वागपि वाक्पदेन वागीन्द्रियेण उच्चार्यमान शब्दः तदपि प्रमाणं भवति। तेनापि न लक्ष्यते ब्रह्म न लक्ष्यते इत्यतः तत्र वाक् न गच्छति। गच्छति इत्युक्ते लक्ष्यते। चक्षुः न गच्छति, चक्षुषा न लक्ष्यते ब्रह्म, वागीन्द्रियेण न लक्ष्यते ब्रह्म वस्तु। किमर्थम्? आत्मभूतत्वात्। आत्मभूतत्वात् कथं ब्रह्मणः तैः भवितुम् अर्हति न इत्यर्थः। मनः अपि मनः अपि न गच्छति इति अव्याहरः कर्तव्यः। मनः अपि न गच्छति। मनव्यापार मनसा यथा अनुमानप्रमाणं
तत्तु मन व्यापार प्रधान प्रमाणम् अनुमानम् यत्र यत्र धूमः तत्र तत्र वह्निः पर्वतः धूमवान् धूमवत्वात् पर्वतः वह्निमान् इति तत्र अनुमान प्रमाणेन वह्निः पर्वतः वह्निमान् इति ज्ञातुं शक्यते तत्र मनोव्यापार प्रधानं भवति अनुमान प्रमाणम् अतः मनःशब्देन अनुमान व्यापार प्रधान मन प्रधान अनुमान प्रमाणमपि लक्ष्यते प्रत्यक्षेन न ज्ञातुं शक्यते प्रत्यक्ष प्रमाणैः अनुमानेन अपि न भवति वस्तुनः ज्ञानं भवितुं न अर्हति अनुमानेन न मनः इति तत्रापि अनुमानं प्रत्यक्षम् उपजीवति इत्युक्ते प्रमाणस्य द्विप्रकारं भवति उपजीवक प्रमाणानि उपजीव्य प्रमाणानि प्रत्यक्षम् उपजीव्य प्रमाणानि प्रत्यक्षम् उपजीव्य प्रमाणम् अन्य प्रमाणानि उपजीवक प्रत्यक्षं विना अनुमानं कर्तुं न शक्यते अतः अनुमानमपि प्रत्यक्षम् उपजीवति उपजीवक उपजीव्य the pramanas which are dependent in the sense the moola pramana is pratyaksha without which anumanam also cannot be done you have to see the smoke has to be seen धूमः अस्ति इति ज्ञानेन एव तत्तु चक्षु इन्द्रियेण एव भवति तेन एव अनुमानं कर्तुं शक्यते पर्वतः वह्निमान् इति तत्र व्याप्तिः अस्ति यत्र यत्र धूमः तत्र तत्र वह्निः इति अनुमान इति न्यायेन इति व्याप्त्या अनुमानं कर्तुं शक्यते अतः अनुमानं प्रत्यक्षम् उपजीवति अतः अत्र ब्रह्म तु प्रत्यक्षातीतम् अनुमानस्यापि अतीतम् इति अतः मनः अपि तत्र न गच्छति इत्यर्थः नो मनः इत्युक्ते लौकिकप्रमाणेन न ज्ञातुं शक्यते इत्यर्थः तत्र चक्षुः न गच्छति वाक् न गच्छति न मनः लौकिकानां प्रमाणां प्रवृत्तिः तत्र न भवति लौकिकप्रमाणैः प्रमाणव्यापारैः वस्तुज्ञानं न भवति ज्ञातुं न शक्यते तदेव अर्थः चक्षुः इति तत्र चक्षुः वाक् इति उपलक्षणरूपेण उक्ताः सन्ति न विद्मः न विजानीमः यतैतदनुशिष्यात् यथा दृश्यमानं किमपि वस्तु भवतु घटपटादिकं घटः पटात् भिन्नः घटः कम्बुग्रीवान् इत्युक्ते तस्य कम्बु इत्युक्ते नेक् घट इस् डिफरेंट फ्रॉम पट कम्बुग्रीवान् कम्बु that is neck is there अतः येन प्रकारेण यथा लौकिक पदार्थानाम् उपदेशः भवति तद्वत् परमपुरुष ज्ञानं ब्रह्मज्ञानं न भवति न विद्मः घटपटादिवत् विशेषेण ज्ञातुं न शक्यते अतः एव न विजानीमः इति विजानीमः विशेषेण न जानीमः वयं कथं विशेषेण न जानीमः कथं विशेषेण उपदिशामः कथं विशेषेण उपदेष्टुं शक्यते न शक्यते अतः एव यथैतदनुशिष्यात् यथा
पूर्वाचारैः अस्माकं प्रति उक्ताः सन्ति तद्वत् एव अस्माभिः अपि उपदेष्टुं शक्यते इति। अन्यदेव तद्विदितात्, अन्यत् विदितात् अन्यत् अविदितात् अपि अन्यत्, अन्यदेव तद्विदितात् परमात्मा स्वरूपं विदितात्, विदितात् इत्युक्ते ज्ञानगोचरात् इत्यर्थः। ज्ञानगोचरात्, ज्ञानविषयात् भिन्नम् अन्यत्, अन्यत् इति। अविदितादपि अन्यत्। अदीत्य अस्य अर्थः दृष्टः एव। अदि इत्युक्ते अन्यत् उपरि इत्यर्थः। अविदितात् ईश्वरः अविदितात् अपि अन्यत् भिन्नः इति। उपनिषत् प्रमाणेन एव वेद्यत्वात् केनापि प्रमाणेन न वेद्यते। अतः यथा पूर्वेषाम् इति षष्ठी विभक्तो अस्ति, तत्र पञ्चमी अर्थे षष्ठी, तदपि आचार्येण उक्तं, भाष्यकारेण उक्तं पञ्चमी अर्थे षष्ठी इति। पूर्वाचार्यैः, यथा पूर्वाचार्येभ्यः आचार्येभ्यः इति शुश्रुम, वयं शुश्रुम, श्रुतवन्तः, यथा श्रुतवन्तः तथा वयम् उपदिष्टवन्तः व्याचचक्षिरे। यथा श्रुतवन्तः वयं पूर्वाचार्येभ्यः तथा उपदेशं कृतवन्तः इति अस्य मन्त्रस्य अर्थः। मन्त्रस्य सारः भवति यत् परमात्मस्वरूपं, ब्रह्मस्वरूपं साकल्येन उपदेश अयोग्यम्। संपूर्णतया तस्य यथा अस्ति तथा उपदेष्टुम् अनर्हम्, अयोग्यं भवति। उपदेश अयोग्यं भवति, अतः एव ज्ञान अयोग्यम् एव अपि। चक्षुरादि इन्द्रिय प्रमाणैः, प्रत्यक्षादि प्रमाणैः ज्ञातुम् अयोग्यं ब्रह्म। अतः एव शास्त्र प्रमाणेन, शास्त्रवाक्येन, शास्त्र शब्दैः एव यथा संप्रदाये उक्तम् अस्ति तद्वत् एव तेन एव वक्तुं शक्यते, उपदेष्टुं शक्यते, ज्ञातुमपि शक्यते। अन्य मार्गः नास्ति इति उक्तम् अस्ति। यथा इति शुश्रुम, वयं शुश्रुम, श्रुतवन्तः पूर्वम् आचार्येभ्यः श्रुतवन्तः। येन श्रुतवन्तः तत्, येन पूर्वेषां तत् व्याचचक्षिरे, तदेव अस्माभिः अपि अत्र तत्प्रकारेण उपदिष्टं। श्रोत्रस्य श्रोत्रं मनसो मनोयत् इति। यद्यपि उपदेशं क्लिष्टं भवति, उपदेशः क्लिष्टः भवति, तथापि ता पूर्वाचार्येभ्यः उक्तः, तथापि अस्माभिः अपि उक्ताः सन्ति। किमर्थं? परमात्मस्वरूपं तथा भवति, तत् स्वरूपं साकल्येन तस्य उपदेश अनर्हं भवति, उपदेश अयोग्यं भवति साकल्येन। अतः एव पूर्वाचार्यभिः येन रीत्या वस्तु वर्णनं क्रियते तथा एव अस्माभिः क्रियते इति अस्य मन्त्रस्य अर्थः। इदानीं भाष्यमपि दृष्टवन्तः। अन्ते कानिचित् वाक्यानि सन्ति, तत् पश्यामः। इदानीं भाष्यं, पदभाष्यं। न तत्र तस्मिन् ब्रह्मणि चक्षुः गच्छति, न तत्र तस्मिन् ब्रह्मणि चक्षुर्गच्छति, स्वात्मनि गमन असम्भवात्। स्वात्मनि गमन असम्भवात्। पुनः पठित्वा वाक्यस्य अर्थः सुलभतया ज्ञातुं शक्यते। स्वात्मनि गमन असम्भवात् अत्र तस्मिन् विषये ब्रह्मविषये चक्षुः न गच्छति, तथा न वाक् गच्छति।
तथा तथा न तथा गच्छति न वा गच्छति वाचो हि शब्दः उच्चार्यमाणः वाचो हि क्षम्यतां वाचा हि शब्दः उच्चार्यमाणः वाचा हि वाचा हि शब्दः कार्यमा शब्दः उच्चार्यमाणः कथं वाचा वागीन्द्रियेण अभिधेयं प्रकाशयति यदा अभिधेयं अभिधेयं प्रकाशयति यदा प्रकाशयति यदा तदा अभिधेयं प्रति वाक् गच्छति इति उच्यते तदा तदा अभिधेयं अभिधेयं प्रति वाक् गच्छति इति उच्यते तस्य च शब्दस्य तन्निवर्तकस्य च करणस्य तस्य तस्य च शब्दस्य शब्दस्य तन्निवर्तकस्य च निवर्तकस्य च करणस्य आत्मा ब्रह्म आत्मा ब्रह्म आत्मा ब्रह्म अतो न वाक् गच्छति अतो न वा अतो गच्छति यथा अग्निः दागकः प्रकाशश्चापि सन् यथा यथा प्रकाश अग्निर्दाकाशापि सन् न न हि आत्मानं प्रकाशयति दगति वा तद्वत् न हि आत्मानं आत्मानं प्रकाशयति दहति वा तद्वत् तद्वत् नो मनः नो नो मनः मनः मनश्च अन्यस्य सङ्कल्पयत्र अध्यवसायत्र च सत् मनश्च अन्यस्य कल्पयित्र सङ्कल्पयत् व्यवसायित्र च सद् सत् अन आत्मानं सङ्कल्पयति अध्यवस्यति च आत्मानं संकल्पयति अध्यवस्यति च तस्यापि ब्रह्म आत्मा इति तस्यापि ब्रह्म आत्मा इति इन्द्रियमनोभ्यां हि वस्तुनः विज्ञानम् इन्द्रियमनोभ्यां हि विज्ञानं विज्ञानम् तदगोचरत्वात् न विद्मः तद्ब्रह्म ईदृशम् इति अगोचरत्वात् न विद्मः तद्ब्रह्म ईदृशम् इति अतो न विजानीमः अतो न विजानीमः एता येन प्रकारेण यथा येन प्रकारेण एतद्ब्रह्म अनुशिष्यात् उपदिशेत् शिष्याय इति अभिप्रायः एतद् एतद् ब्रह्म अनुशिष्यात् उपदिशेत् शिष्यायः अभिप्रायः यद्धि करणगोचरं तत् अन्यस्मै उपदेष्टुं शक्यम् यद्धि करणगोचरं तदन्यस्मै उपदेष्टुं शक्यम् जातिगुणक्रियाविशेषणैः जातिगुणक्रियाविशेषणैः इत्युक्ते इत्युक्ते शब्दप्रवृत्तिनिमित्तत्वात् अन्यस्मै उपदेष्टुं शक्यम् इति यदि वस्तु कर्णगोचरं यत् कर्णगोचरं भवति तस्य उपदेशः तत् अन्यस्मै शिष्याय अन्यस्मै इत्युक्ते शिष्याय अन्यस्मै उपदेष्टुं शक्यं शब्दप्रवृत्तिनिमित्तत्वात् किन्तु ब्रह्म न तु ब्रह्म जातिः नास्ति जाति इति उक्ते तत्र एकस्य अधिकः एकस्य यदा वृक्षजाति अथवा पशुजाति न तु केवलम् एकः एव पशुः वर्तते द्वौ वा अधिकं पशवः वर्तते तदेव तदा एव वक्तुं शक्यते पशुजातिः वृक्षजातिः इति कति ब्रह्म सन्ति ब्रह्म तु एकमेव अद्वितीयं ब्रह्म अतः ब्रह्मणः जातिः नास्ति गुणः अस्ति वा न तु कथं तत्तु विशेषणस्य ब्रह्म न तु विशेषणं सर्वस्यापि अधिष्ठानभूतत्वात् गुणः नास्ति क्रिया अविक्रियः ब्रह्म विशेषण इत्यादिभिः सम्बन्धः अत्र विशेषणैः इत्युक्तः सम्बन्धः
शब्दप्रवृत्ति इत्युक्ते शब्दप्रवृत्ति निमित्तत्वं नास्ति, अतः उपदेष्टुं न शक्यम् अशक्यत्वात् जातिगुणक्रियाविशेषणैः उपदेष्टुं न शक्यम्। न तत् न तज्जात्यादि न तज्जात्यादि तज्जात्यादि विशेषणवत् ब्रह्म विशेषणवत् विशेषणवत् ब्रह्म तस्मात् विषमं शिष्य अनुपदेशेन तस्मात् तस्मात् शिष्य शिष्य अनुपदेशेन शिशमं क्लिष्टं भवति, कठिनं भवति। शिष्य अनुपदेशेन उपदेष्टुं क्लिष्टं विषमं भवति। प्रत्यायितुम् इति प्रत्यायितुम् इति प्रत्यायितुम् इत्युक्ते बोधयितुं ज्ञापयितुम् इत्यर्थः। उपदेशे तदर्थग्रहणे च उपदेशे उपदेशे तदर्थग्रहणे च यत्न अतिशयकर्तव्यतां दर्शयति। यत्न अतिशय यत्न कर्तव्यतां अतिशयकर्तव्यतां दर्शयति दर्शयति। न विद्मः न विजानीमः यतैतदनुशिष्यादिति। न न विद्मः विद्मः न न विद्मः न विजानीमः यतेत अनुशिष्याति अनुशिष्यात् इति। अत्यन्तमेव अत्यन्तमेव उपदेश प्रकार प्रत्याख्याने प्राप्ते उपदेश प्रकार उपदेश प्रकार प्रत्याख्याने प्रत्याख्याने प्राप्ते प्राप्ते तदपवादः अयमुच्यते। तदपवादः तदपवादः अयम् अयमुच्यते। उच्यते। प्रत्याख्यानम् इत्युक्ते कोऽर्थः प्रत्याख्यानम्? उपदेश प्रकार प्रत्याख्याने उपदेश प्रकारं प्रमाणैः ज्ञातुम् अशक्यत्वात् उपदेश प्रकार प्रत्याख्याने dismissing अत्यन्तमेव cannot be conveyed absolutely, therefore prapte sati, when it cannot be when there is dismissal of the upadesha of brahma completely absolutely, tatsya tatra apavadaha ayamuchyate, there is apavada आगमवाक्येन ज्ञातुं शक्यते। सत्यम् एवं प्रत्यक्षादिभिः प्रमाणैः यक्षादिभिः प्रमाणैः न परः प्रत्यायितुं शक्यः। न परः परः प्रत्यायितुं प्रत्यायितुं शक्यः। आगमेन तु शक्यते एव प्रत्यायितुम् इति। आगमेन तु आगमेन तु शक्यते शक्यत एव प्रत्याययितुम् इति। श्रुत्या एव शक्यते प्रत्यायितुं बोधयितुं, न तु प्रत्यक्षादिप्रमाणैः। प्रत्यक्षप्रमाण अविषयत्वात् प्रत्यायितुं न शक्यः। श्रुत्या एव श्रुतिवाक्येन एव शक्यते प्रत्यायितुम्। तत् उपदेशार्थम् आगमम् आह। तत् उपदेशार्थम् आगमम् आह। अन्यदेव तद्विदितादतो अविदिताददि इति। अन्यदेव तद्विदितादतो अविदिताददि इति। अन्यदेव पृथक्केव अन्यदेव अन्यदेव पृथगेव तत् यत् प्रकृतं श्रोत्रादीनाम् तत् यत् तत् प्रकृतं यत् प्रकृतं श्रोत्रादीनाम् श्रोत्रादीनाम् श्रोत्रादि इति उक्तम् अविषयश्च तेषाम् श्रोत्रादि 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 युक्तम् इति अविषयस्य तेषाम् विषयश्च तेषाम्। तत् विदितातन्यत् एव हि। तत् विदितात् अन्यत् एव हि। विदितं नाम विदितं विदितं नाम नाम यत् विधिक्रियया अतिशयेन आप्तं तत् विधिक्रिया कर्मभूतम्।
यत् विधिक्रियया क्रिया अतिशयेन अतिशयेन तद्विधि क्रिया कर्म भूतम् तत् विधि क्रियया कर्म भूतं कर्म भवति कर्मकारकं भवति ग्रामर विद धातु विद ज्ञाने सकर्मक धातुः कर्म भवति विधि क्रियायाः कर्म भवति कर्म भूतं भवति कर्मकारक अतिशयेन यत् विधि क्रियया ब्रह्मण कर्म भवति तत्तु कर्ता अपि कर्म अपि सर्वाणि कारकाणि ब्रह्म एव अथवा एतावदुक्त्वा कारक उपमर्दनं करोति गीता ब्रह्मार्पणं ब्रह्मविहि तत्र ब्रह्म एव अर्पणम् अर्प्यते अनेन इति करणं करणकारक अर्पणं बैडल् चमसः तदपि कर्णकारकं ब्रह्मार्पणं ब्रह्म अविहि यत् पूयते अग्नौ अविहि यत् दत्तं तदपि ब्रह्म एव ब्रह्मार्पणं ब्रह्मार्पणं ब्रह्मविहि ब्रह्माग्नौ ब्रह्म अग्निः अपि अग्नौ इति अधिकरणकारक तदपि ब्रह्म एव केन अभिः अग्नौ केन अग्नौ दीयते ब्रह्मणा कर्ता कर्ता कर्त्रा ब्रह्मणा इति कर्त्रा कर्तृकारकं तदपि ब्रह्म एव अतः सर्वाणि कारकाणि ब्रह्म इत्युक्ते ब्रह्म कारकं न भवति अतः कथं कर्म कारकं कर्म विषयं भवति न भवति यदि क्रियया विदितम् इत्युक्ते विधिक्रियया कर्मभूतं यत् तत् विदितं नाम अविदितं विदितं न भवति क्वचित् किञ्चित् कस्यचित् विदितं स्यादिति क्वचित् किञ्चित् कस्यचित् विदितं स्यात् इति सर्वमेव व्याकृतं विदितम् एव सर्वमेव व्याकृतं विदितम् एव तस्मात् अन्यदेव इत्यर्थः तस्मात् अन्यदेव इत्यर्थः विदितात् अन्यत् अस्य अर्थः विदितात् व्याकृतात् अन्यत् ब्रह्म वस्तु अविदितम् अज्ञातं तर्हि इति प्राप्ते आह अविदितम् अज्ञातं तर्हि इति प्राप्ते आह अतो अपि अथो अपि अविदितात् अविदितात् विदित विपरीतात् अव्याकृत विद्यालक्षणात् विदित विपरीत लक्षणात् I think we are reading for the third or fourth time. Should not have problem in reading. व्याकृत बीजात् अधि इति उपरि अर्थे अधि इति उपरि अर्थे लक्षणया अन्यत् इति इत्यर्थः लक्षणया अन्यत् इति अर्थः यद्धि यस्मादधि उपरि भवति यद्धि यस्माद् उपरि भवति तत् तस्मात् अन्यत् इति प्रसिद्धम् तत् तस्मात् अन्यत् इति प्रसिद्धम् विदितात् अन्यत् अविदितात् अन्यत् विदितात् इति इत्युक्ते व्यक्तात् अन्यत् यथा पञ्चदश्यां दृष्टम् अव्यक्तमाया व्यक्तमाया अव्यक्तमाया अविदितं व्यक्तमाया जगत् जगत् रूपेण वर्तते पंच भूतानि पंच भौतिकानि अव्यक्तमाया वैषम्यात् अमायमयताम् अपि इति गतवर्गे दृष्टवन्तः अव्यक्तमायात् तदेव अव्यक्त अव्याकृत व्याकृत बीज व्याकृत
बीजात् अव्यक्तात् अव्यक्त मायायाः माया तत् मायात् मायायाः इति मायायाः अविदितात् इत्युक्ते अव्यक्त मायायाः अदि उपरि भिन्नः विलक्षणः इत्यर्थः विदितात् व्यक्तमायायाः अपि विदितात् अन्यत् पृथक् एव विलक्षणः विदितात् अन्यत् व्यक्तात् अन्यत् अविदितात् अन्यत् अव्यक्तात् अन्यत् न तु कारणं न तु कार्यं भवति विदितं यत् तदा आचार्येण अत्र उक्तं व्याकृतम् इत्युक्ते कार्यं कार्यस्य कारणं भवितुम् अर्हति कारणम् अव्यक्तमाया कार्यं व्यक्तमाया व्यक्तमायायाः अन्यत् अविदितात् अन्यत् विदितात् अन्यत् व्यक्तमायायाः अन्यत् कार्यात् अन्यत् इत्युक्ते कारणं भवितुम् अर्हति न तदपि न अविदितादपि अन्यत् अव्यक्तमायायाः अपि अन्यत् कारणमपि न भवति कार्यं न भवति कारणम् अपि न भवति कार्यत्व निषेधेन कारणं भवितुम् अर्हति तदपि निषेधः क्रियते अविदितात् अन्यत् इति कारणमपि न भवति इत्युक्ते ब्रह्म न तु कार्यं न तु कारणं मायासहित ब्रह्म एव जगतः कारणं भवति मायासहित ब्रह्म न तु ब्रह्म कार्यं कारणं भवति कारणत्वं ब्रह्मणः कारणत्वमपि मिथ्या कार्यत्व मिथ्यात्वात् ब्रह्मणः कारणत्वम् अपि मिथ्या एव अतः विदितात् अन्यत् अविदितात् अन्यत् अदि इत्युक्ते उपरि भिन्नः विलक्षणः इत्यर्थः पृथक् एतत् पर्यन्तं दृष्टवन्तः यः अस्यापि दृष्टमेव अस्य अनुच्छेदः अस्यापि यदि दृष्टः पुनः एकवारं पश्यामः एय उपादेय विदितात् अन्यत् अविदितात् अन्यत् इति वाक्यस्य तात्पर्यः कः इति अस्मिन् अनुच्छेदे आचार्येण उक्तः अस्ति तदपि दृष्टवन्तः यद्यपि दृष्टं पुनः एकवारं पश्यामः यत् विदितं यत् विदितं यत् विदितं तद् अल्पम् तद् तद् अल्पम् अल्पम् मर्त्यं दुःखात्मकं च इति हेयम् मर्त्यं दुःखात्मकं आत्मकं च च इति हेयम् इति हेयम् तस्मात् विदितात् अन्यत् ब्रह्म इति युक्ते तु तस्मात् विदितात् अन्यत् ब्रह्म इति ब्रह्म उक्ते इत्युक्ते तु अहेयत्वम् उक्तम् हेयत्वम् उक्तम् अहेयत्वम् उक्तम् इति युक्ते तु अहेयत्वम् उक्तम् हेयम् इत्युक्ते किम् कोऽर्थः हेयम् इतोवर्गे दृष्टवन्तः हेयम् हा धातोः कृदन्तरूपम् ओहात्यागे हा टु गिव् अप् ओहात्यागे यत् प्रत्ययं योजयित्वा हेयं भवति सूत्रमपि उक्तं यत् विदितं चक्षुषा श्रोत्रेन्द्रियैः किमपि यत् विदितं प्रत्यक्षप्रमाणैः तत् कार्यत्वात् अल्पं भवति तत् यत् विदितं तत् व्यक्तं भवति व्यक्तः व्यक्तं भवति इत्युक्ते कार्यं भवति कार्यत्वात् कृतत्वात् तत् अल्पं भवति परिच्छिन्नं भवति यत् कृतं तत् अनित्यं यत् कृतं तत् अल्पम् अनित्यत्वात् अल्पम् अल्पत्वात् अनित्यम् अतः मर्त्यं कालेन गच्छति अपि दुःखात्मकमपि भवति न तु शाश्वतं भवति
अशाश्वतं भवति अतः दुःखरूपं भवति इत्यतः दुःखात्मकम् अतः किं करणीयं तस्य तं त्यक्तव्यम् अतः त्यक्तव्यमिति हेयं यत् विदितं तत् त्यक्तव्यं हेयम् इति दुःखात्मकत्वात् हेयम् इति कथं हेयम् इति उक्तं भाष्यकारः उक्तम् अस्ति श्रुतिमादाय अथवा अनुभवमादाय यत् अल्पं भवति यत् अनित्यं भवति तत् दुःखात्मकं भवति अतः एव धर्मार्थ काम पुरुषार्थाः परिच्छिन्न पुरुषार्थाः तेन अत्यंत सुख प्राप्तिः न भवति इति अज्ञात्वा एव पुरुषः तान् प्रति गच्छति दुःखम् अनुभवति दुःखात्मकम् अतः एव हेयम् इति गिवन अप तस्मात् विदितात् अन्यत् किं ब्रह्म इति उक्ते when it is said brahma is different from that इत्युक्ते विदितात् अन्यत् different from that अतः इत्युक्ते तु अहेयत्वम् उक्तम् विदितात् अन्यत् अतः न हेयम् अहेयत्वम् the status of being that being should not be given up कस्य ब्रह्मणः अहेयत्वम् उक्तम् ब्रह्म तु न तु अल्पम् तत्तु सत्यं नित्यं न तु दुःखात्मकम् आत्मस्वरूपं स्वरूपत्वात् तस्य अहेयत्वम् उक्तं ब्रह्मणः विदितात् अन्यत् इत्युक्ते ब्रह्मणः अहेयत्वम् उक्तम् it cannot be given up विदितात् अन्यत् इति उक्ते अतः अहेयत्वं ब्रह्मणः हेयात् भिन्नम् अहेयं न हेयम् अहेयम् नेक्स्ट टाइम तथा अविदितादधि तथा अविदितादधि तथा अविदितात् अधि इति उक्ते इति युक्ते ते अनुपादेयत्वम् उक्तं स्यात् अनुपादेयत्वं स्यात् उक्तं स्यात् न उपादेयम् अनुपादेयम् अनुपादे न उपादेयम् नञ्च उपादेयम् पदस्य व्युत्पत्ति कथं भवति दाधातोः यत् प्रत्ययं कृत्य प्रत्ययं योजयित्वा उपदापूर्वक दाधातोः उपादेयम् that must be included, that must be accepted इति युक्ते कारणम् इत्यर्थः उपादेयम् इत्युक्ते कारणम् अनुपादेयम् न तु कारणम् अकारणम् ब्रह्म कार्यं न भवति अहेयत्वम् उक्तं कार्यत्वस्य निषेधः ब्रह्मणः कारणत्वस्यापि अनुपादेयत्वं ब्रह्मणः न तु कारणमपि भवति यथा उपादानकारणं मृत् घट निर्माणे मृत् उपादानकारणं भवति तेन एव कुम्भकारः मृत्तिकम् उपादात् मृत्तिकेन घटं करोति कुम्भकारः निमित्तकारणम् उपादानकारणं तु मृत् उपादीयते इति उपादानकारणेन निमित्तकारण कुम्भस्य निर्माणं करोति अतः उपादेयः इत्युक्ते तत्र निमित्त तत्र उपादानकारणं तद्वत् ब्रह्म उपादानकारणं न भवति अतः न उपादेयम् अनुपादेयम् इति ब्रह्म कारणत्वात् ब्रह्म न कारणं भवति अतः अविदितात्
अन्यत् कारणात् न तु कारणं भवति अतः अकारणत्वात् तस्य उपादेयः न करणीयः इत्यर्थः अनुपादेयं ब्रह्म अनुपादेयं तदेव भाष्यकारेण अग्रिमवाक्ये उक्तं किमुक्तं कार्यार्थं हि कारणं कार्यार्थं हि कारणं all these sentences we have seen it's a division only in detail we have seen कारणम् अन्यत् अन्यत् अन्येन उपादीयते अन्यत् अन्येन अन्यत् उपादीयते अन्येन उपादीयते केन उपादीयते कुम्भकारेण तथा दृष्टान्ते कुम्भकारेण उपादीयते किम् उपादीयते स्वस्मात् भिन्नः अन्यत् वाट् मृत् तदेव कारणं भवति कस्य किमर्थं कार्यार्थं घट कार्यार्थं कारणं मृत् तत् स्वस्मात् अन्यत् निमित्त कारणात् अन्यत् उपादान कारणं तं कारणम् उपादीयते कः कुम्भकारः maker is different from the material. The maker gets a material for what? For producing the product. Like in the case of the Gata. Gatakaraha Mrida Kumbham Karoti. Mridaha Upadanam Swasmat Anyat Mrit Tam Upadiyate Tena Gata Nirvanam Karoti. Nimitta Karana Rupa Gatakaraha. Tatra Brahma निमित्तकारेण उपादीयते किम् उपादानं कारणं ब्रह्मणा उपादानम् अनुपादेयं ब्रह्मणः अनुपादेयत्वम् उक्तम् इत्युक्ते ब्रह्म न कारणं भवति तदेव तात्पर्यः विदितात् अन्यत् इति वाक्यस्य कारणस्य उपादेयत्वं कार्यस्य हेयत्वं ब्रह्म अकार्यत्वात् अहेयत्वम् उक्तम् अकारणत्वात् अनुपादेयत्वम् उक्तम् कारणम् इत्युक्ते उपादेयम् pot maker takes up the mrit it takes upadana upadiyate means it takes kimartham gatakaryartham swasmat anyat mrit tat mrit upadana karam tam upadiyate gatakarah ataha here it is brahma is not something to be taken up therefore it is not a cause it is not a upadana karanam न भवति अहेयत्वात् न कार्यं भवति अनुपादेयत्वात् कारणमपि न भवति इत्यर्थः तदेव हेय उपादेय व्यतिरिक्तत्वम् उक्तमस्ति अत्र अतश्च therefore अतश्च अतश्च न वेदितुः न न वेदितुः वेदितुः अन्यस्मै प्रयोजनाय अन्यत् उपादेयं भवति इति अन्यस्मै अन्यस्मै प्रयोजनाय अन्यत् उपादेयं भवति उपादेयं इति भवति इति किमर्थं न भवति इति अत्र उक्तमस्ति वेदितुः वेत्ता वेदितृ फॉर दी नोवर अन्यस्मै प्रयोजनाय संप्रदान अन्यस्मै प्रयोजनाय अन्यत् उपादेयं न भवति वेदितुः for the knower Brahma cannot become the upadeya cannot become the an object to be taken up because it is not upadanam anupadeyam Brahma upadeyam na bhavati kasya vedituhu for the knower anyasmai prayojanaya for the purpose of for some anyasmai for the purpose which is different purpose anyasmai prayojanaya for different purpose for different prayojanam anyasmai prayojanaya vedituhu for the knower Brahma upadayam navati yata kumbhakara kumbham karoti kimatam kumbham karoti अन्यस्मै प्रयोजनाय कुम्भं करोति
तद्वत् ब्रह्म भवति वा उपादेयं न भवति, वेदितुः न भवति। अत्र ब्रह्म ज्ञानविषयः, अतः वेदितुः ब्रह्म यथा दृष्टान्ते तत्तु व्यतिरेकदृष्टान्त। कुम्भकारः कुम्भं करोति, किमर्थं कुम्भं करोति? अन्यस्मै प्रयोजनाय। तत्र मृत् उपादानम् उपादेयत्वम् अस्ति मृदः। अत्र ब्रह्म ज्ञानविषयः, अतः वेदितुः फॉर द नोबल ब्रह्म उपादेयं न भवति इत्युक्ते अनुपादेयत्वम् एव अविदितात् इति पदेन उक्तम् अस्ति। अनुपादेयत्वम् उपादेयं न भवति वेदितुः अन्यस्मै प्रयोजनाय। You understand the drishtanta, dashtanta also. Drishtanta, even though not said here. Anyasme prayojanaya yata ghatakaraha ghatam karoti. Tadvat atra. Tatra ghatakriya. Atra tu jnana kriya eva. Ataha vedituhu. Vedituhu, the knower, anyasme prayojanaya. Anyasme prayojanaya anyat upadeyam na bhavati. Brahma cannot become an object to be taken up for the purpose other than oneself or the knower. Because it is not a karanam. It is not upadanam. Ataha anupadeyatvam, the status of being not a karanam. Aheyatvam, akaryatvam, brahmanaha, anupadeyatvam, akaranatvam. कार्य कारणात् अतीतः अतएव अविदितात् विदितात् अन्यत् अविदितात् अन्यत् इति उक्तम् अस्ति। ब्रह्म न कार्यं भवति अतः न हेयं, ब्रह्म न कारणं भवति अतः न उपादेयम् अनुपादेयम्। हेयत्वम् अनुपादेयत्वं ब्रह्मणः, the status of being not a karya or not a karana इति उक्तम् अस्ति। एवं विदित अविदिताभ्याम् अन्यत् इति। एवं एवं विदिताभ्याम् अन्यत् इति अन्यत् इति हेय उपादेय प्रतिषेधेन हेय उपादेय प्रतिषेधेन स्वात्मनः अनन्यत्वात् स्वात्मनः अनन्यत्वात् ब्रह्म विषया जिज्ञासा शिष्यस्य निवर्तिता स्यात्। ब्रह्मविषया जिज्ञासा शिष्यस्य निवर्तिता स्यात्। इम्पोर्टेंट वाक्यम्। विदितात् अन्यत् ब्रह्म अविदितात् अन्यत् ब्रह्म। तेन किं भवति? शिष्यस्य जिज्ञासा, शिष्यः तु जिज्ञासुः, ब्रह्म ज्ञातुं तस्य इच्छा अस्ति। यदि विदितात् अन्यत् अविदितात् अन्यत् इति उक्तम् अस्ति तर्हि शिष्यस्य जिज्ञासायाः किं भवति? जिज्ञासा अपगच्छति एव किल? न। येय उपादेय प्रतिषेधेन विदिता अविदिताभ्याम् अन्यत् इति। हेय उपादेय प्रतिषेधेन नेगेटिंग हेयत्वम् उपादेयत्वं तु ब्रह्म इत्युक्ते ब्रह्म स्वात्मनः अनन्यत्वात्, न तु स्वात्मनः अन्यत्वात्, आत्मनः अनन्यत्वात् न अन्यत् भवितुमर्हति। स्वात्मनः ब्रह्मणः अनन्यत्वात्, not separate from oneself। अतः जिज्ञासा शिष्यस्य जिज्ञासा निवर्तिता स्यात्। यथा निवर्तिता मीन्स goes away। शिष्यस्य
ब्रह्म जिज्ञासा ब्रह्म विषय जिज्ञासा शिष्यस्य निवर्तिता स्यात्. The desire for the knowledge of the disciple will go away. It means what? न तु विषयः न तु पदार्थः. ब्रह्म वस्तु न तु कोऽपि पदार्थः. कोऽपि पदार्थः यदि पदार्थः चेत् तस्य विदितं भवति. तस्य ज्ञानं तस्य विदितं भवति, ज्ञातुं शक्यते. स्वात्मनः अनन्यत्वात् स्वस्मात् अभिन्नः ब्रह्म. अतः तस्य जिज्ञासा परविषय पदार्थविषय तस्य जिज्ञासा निवर्तिता स्यात्. इत्युक्ते his desire for searching Brahma in the external world will go away. Natu Vishayaha. Brahma is not an object. It is oneself. Therefore, you will not look for Brahma as an object. Vishayavat, Lokike Vishayavat, Tasya Brahma Jignasa, Ya Jignasa Purvam Abhavat, Tat Nirvartita Syat. The Jignasa, what is that? The desire to know. Jignasa Natum Icha Jignasa. Brahma Jnatum Ichati Shishyaha. Ataha eva itastataha gatva antime Guru Sannidhim Prapya yata tadviti pranipatena pariprashnena sevaya gitaya muktam tadvat. Atra शिष्येन प्रश्नः क्रियते. जिज्ञासा ब्रह्मविषया जिज्ञासा शिष्यस्य निवर्तिता भवति. जिज्ञासा ज्ञातुम् इच्छा निवर्तिता स्यात्. The desire for knowledge of Brahma as an object, that is to be understood. स्वात्मनः अनन्यत्वात् न तु ब्रह्म अनात्मा भवति. अतः अनात्मरूप जिज्ञासा यत् वर्तते पूर्वं तत् अनात्मरूप जिज्ञासा. जिज्ञासा was there, not knowing that Brahma is himself. He thought it is an object, something to be known. Anatma Brahma न तु अनात्मा. अनात्मा इति पूर्वं तेन मन्यते. अतः जिज्ञासा सा जिज्ञासा उपदेशानन्तरं निवर्तिता स्यात्. विदिताभ्या मन्यते इति उक्ते सति तेन उपदेशेन आचार्येण उक्तः. अतः ब्रह्मविषया जिज्ञासा निवर्तिता स्यात्. अनात्म पूर्वम ब्रह्म अनात्मवत् अनात्म विषयवत् इति मत्वा तं ज्ञातुं तस्य जिज्ञासा आसीत्. सा जिज्ञासा इदानीं निवर्तिता स्यात्. That जिज्ञासा will go away now. किमर्थं? स्वात्मनः अनन्यत्वात्. पूर्वं तेन एतावत् तेन मन्यते. किम्? आत्मनः अन्यः, आत्मनः अन्यम्, आत्मनः अन्यम् अस्ति ब्रह्म. अतः ब्रह्म ज्ञातव्यम् इति. किन्तु विदित अविदिताभ्याम् अन्यत् इति उक्तद्वारा हेय उपादेय प्रतिषेधेन स्वात्मनः अनन्यत् ब्रह्म आत्मा इति ज्ञात्वा तस्य जिज्ञासा, तस्य लौकिक विषयेषु या जिज्ञासा वर्तते पूर्वं तत् निवर्तिता स्यात्. That जिज्ञासा will go away. The desire for knowing Brahma as an object, as a vishaya, अविषयत्वात्. ब्रह्मणः अविषयत्वं ज्ञात्वा न तु विषयः भवति. पदार्थवत्, लौकिक पदार्थवत् ब्रह्म
कोऽपि विषयः न भवति इति ज्ञात्वा तस्य जिज्ञासा, द डिसैर् फॉर नोइंग, जिज्ञासा तस्य प्रवृत्तिः निवर्तिता स्यात्, that will go away. अतः you will stop searching Brahma as an object because it is not different from me. Swatmanah ananyatvat न अन्यत् ब्रह्म अहमेव तत् ब्रह्म इति तदेव उक्तम् अस्ति विदिता विदिताभ्याम् इति। न हि अन्यस्य स्वात्मनः न हि अन्यस्य स्वात्मनः स्वात्मनः विदित विदिताभ्याम् अन्यत्वम् विदित विदित अविदिताभ्याम् अन्यत्वम् अन्यत्वं वस्तुनः सम्भवति वस्तुनः सम्भवति भवति इति आत्मा ब्रह्म इति एषः वाक्यार्थः। इति इति आत्मा ब्रह्म ब्रह्म इति इति एषः एषः वाक्यार्थः। वाक्यार्थः। अयमात्मा ब्रह्म अयमात्मा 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 ब्रह्म ब्रह्म य आत्मा अपगतपाप्मा ये आत्मा आत्मा अपहतपाप्मा यत् साक्षात् अपरोक्षात् ब्रह्म यत् यत् साक्षात् साक्षात् अपरोक्षात् अपरोक्षात् ब्रह्म ब्रह्म य आत्मा सर्वान्तरः इत्यादि श्रुत्यन्तरेभ्यः च इति। य यः आत्मा य आत्मा सर्वान्तरः सर्वान्तरः इत्यादि इत्यादि श्रुत्यन्तरेभ्यः श्रुत्यन्तरेभ्यः च इति। इति श्रुत्यन्तरम् अन्याश्रुतिः इति मयूरविंशकादयः मयूरविंशकादि समासः कर्मधारया श्रुत्यन्तरेभ्यः इति पंचमी श्रुत्यन्तरेभ्यः च इति। स्वात्मनः अन्यस्य वस्तुनः किमपि वस्तु यदि स्वात्मनः अन्यस्य विदित विदिताभ्याम् अन्यत्वं न संभवति। अन्यस्य स्वात्मनः विदित विदिताभ्याम् वस्तुनः न संभवति इति। अयम् आत्मा एतत् ब्रह्म, अयमात्मा ब्रह्म इति। आत्मा ब्रह्म भवति, तदेव अस्य वाक्यस्य सारः। आत्मा ब्रह्म स्वात्मनः अन्यस्य वस्तुनः विदित विदिताभ्याम् अन्यत्वं, the status of being known and unknown, न संभवति। कस्य अन्यस्य वस्तुनः, स्वात्मनः अन्यस्य वस्तुनः न संभवति। प्लीज ट्राई टू अंडरस्टैंड। अतः आत्मा ब्रह्म इति वाक्यार्थः। न इति न क्रियापदेन सह पठितव्यं। न संभवति। किं न संभवति? कस्य न संभवति? वस्तुनः संभवति। किं न संभवति? अन्यत्वं। वस्तुनः अन्यस्य वस्तुनः स्वात्मनः विदित विदिताभ्याम् अन्यत्वं वस्तुनः अन्यत्वं न संभवति। When it is said vidita viditabhyam anyat, different from known, the status of being known and unknown. Vidita viditat aviditat tabhyam, vidita viditabhyam anyatvam. Anyatvam, the status of being different from known and unknown. That cannot be anything different from oneself. Swatmanah anyat न भवितुम् अर्हति। स्वात्मनः अन्यस्य वस्तुनः न संभवति। The sentence is very tricky. You need to understand. अन्यस्य, स्वात्मनः अन्यस्य, different from oneself. Different from oneself is not possible. When it is said vidita aviditabhyam anyatvam, when a vastu enjoys status of
being different from known and unknown, that cannot be different from oneself. That is the meaning. Very beautiful sentence. For anything different, for anything other different than oneself, the status, the viditabhyam anyatvam, the status of anyatvam being, the status of being different from the known and unknown, not possible. For what? For anything different from oneself. For any vastu, for any thing, any object which is different from oneself, that cannot enjoy the status of being different from known and unknown. Therefore, it must be myself. Aham Atma. Ataha Atma Brahma iti eshaha eva vakyartaha. Vidita viditabhyam ityukte Atma Brahma iti. Swatmanah ananyatvat. Swatmanah ananyatvat. Purvamuktam Swatmanah ananyatvat. Aham Brahma iti. Swatmanah anyasya. Anyatvam. Vastunah anyatvam na sambhavati. Otherwise, you can take simple. Swatmanah anyasya. Anyatvam na sambhavati. Vidita viditabhyam. By saying vidita viditabhyam anyatvam. Anyatvam, the status of being different when it is attributed to known and unknown. Then that cannot be different. That cannot be for a thing which is different from oneself. Anyasya vastunaha, swatmanaha anyasya bhavitum na argati. Therefore, Atma Brahma iti yashaha vakyartaha bhavati. Hope you understand the sentence. Ayam Atma Brahma iti atra acharyena anya Shruti-bhyaha Pramana-rupena vakyani uttani. Ayam Atma Brahma. Ayam Atma. Ayam Atma Aparoksha Atma. Saprakasha Atma. Aham Aham iti sada bhami. Aham asti sada bhami. Atma Brahma iti. Iti Apagata Papma. Apagata Papma. Papa Ragitaha iti artaha. Papa Rahityam. Apagata Papma. Papaha api punyamapi nasti. Punya papa atitaha. Punyamapi nasti, papamapi nasti. Iti Chandogya Upanishadi uktam. Apagata papma. Papa rahitaha atma. Yata sakshat aparokshat brahma. Brahma sakshat aparokshat. Sakshat iti panchami vibhakta uttah asti tatapi tasya pratama vibhakti parinamam krutva yat sakshat aparokshaha. Sakshat Brahma tu aparoksham. Aparoksham Brahma, atu paroksha. Atu parokshaha. Atu paroksham bhavati Brahma. Brahma tu nitya aparoksha. Ityukte sakshat. Sakshat aparokshat Brahma iti. Aham aham iti sada spurati. Aham aham iti sada bhami. Aham asmi. Ataha swarupah. Sakshat ityukte swarupatah. Ataha kopi kimapi pramanam na avashyakam. Pratyaksha. Tato sakshi pratyaksha. Tasya kopi tasya kimapi pramanena nishedaha bhavitum na argati. Self-evident, self-shining, saprakashaha atma, sakshat nitya aparokshaha atma brahma iti. Sakshat aparoksha ityukte atma. Tat brahma, saha brahma, atma brahma iti.
यह आत्मा सर्वान्तरः, यह आत्मा सर्वान्तरः सर्वेषु भूतेषु अधिष्ठान रूपेण वर्तते इति ब्रह्म एव आत्मा इति इत्यादि श्रुत्यन्तरेभ्यः अन्यश्रुतिभ्यः इति आत्मा ब्रह्म इति उक्तम्। अन्यश्रुतिभ्यः अपि अन्यश्रुतेभ्यः इति पंचमी विभक्तौ अस्ति, बिकॉज इट इज सेड इन अदर उपनिषद्स। एतौ अर्थे श्रुत्यन्तरेभ्यः अन्यश्रुतिभ्यः हेतु अर्थे पंचमी अत्र। अतः आत्मा ब्रह्म भवति। श्रुत्यन्तरेभ्यः अन्यश्रुतिभ्यः इति पंचमी अर्थे उक्तम् अस्ति, पंचमी विभक्तिः अस्ति हेतु अर्थे। अतः अन्यश्रुतिभ्याम् अन्यश्रुतिभ्यः अन्यश्रुतिभिः अपि आत्मा ब्रह्म एव उक्तम्, आत्मा ब्रह्म एव इति उक्तम् अस्ति। अतः अत्रापि स्वात्मनः अनन्यत्वात् ब्रह्म विदितविदिताभ्याम् अन्यत् इति स्पष्टम् अस्ति। अंतिम अनुच्छेदः प्रत्यहात्मा ब्रह्मैक्योपदेशः। आगामि कक्षायां पश्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवादः। धन्यवादः गुरुजी। धन्यवादः गुरुजी। धन्यवादः शरण जी। धन्यवादः। धन्यवादः जी। धन्यवादः।